गणपतिगुं हवामहे प्रियाणां प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वदो ममाहमजानि गर्भधामा त्वमजासि गर्भधम् गायत्री त्रिशब्दागत्यनुष्टुपन्त्यागः बृहत्विहाककुशूचिभिः साम्यान्ततव द्विपदाजाश्च दुपदा त्रिपदाजाश्च गर्भदाः विक्षन्दाजाश्च षडन्दाः सूचिभिः साम्यान्ततवा सह सोमाः सह छन्दस आवृतः सह ब्रह्मारिखयः सप्तदेव्याः पूर्वे काम्पन्तामनुदिशरीरा अन्नवालेभिरेर्द्यो नरसिन्नाहुं जागृतो दोरमुदयति दैवं तस्मैवेदुरङ्गमज्योतिघाञ्ज्योतिरेकन्दन्मे मनः शिवसङ्कल्पसु येन कर्माण्या पशु मणिगिणोदिते गणवन्ति विदधे सुधीराः जलपूर्वं च क्षमन्तः प्रयान्तन्मे मनः शिवसङ्कल्पसु जितपुण्यानमुदचेतो धृतिज्योतिरन्तरमृतं प्रजासो स्वान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जैनेदं भूतं भुवनं भवियद्वरिग्रहीतममृतेन सर्वम् जेन दिग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जिस्मिन्नितः सामददो गुपिस्मिन् प्रतिष्ठितारधनाभाविवाराः जिस्मिश्चितगो सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुभारतिस्मानिव जन्मानुज्ञान्ने नीयते देशुभिर्वाजिना इवा प्रतिष्ठं जलजिदं च विष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं सहस्रशीलिका पुरुषः सहस्राक्षः सहस्रपादः स भूमिगों सर्वतिस्मृतमात्रातिष्ठदशाङ्गुलां पुरुष एवेदभो सर्वं जगभूतं च भाव्यं माहुतामृतशेषानो जदन्नेनातिरोहति एतावानस्य महिमादो जायाश्च पूर्वः पादोष स्वाभूतानि द्विवाद्यामृतं दिवि विवादोद्भवैतपुरुषः पादोस्याः पादोस्तेः पुनः ततो विपन्तग्रां सासनानशने अभीततो विराडजायत विराजो अलिपूरुषः सजातो अत्यदित्यजपशात् भूमिमतो पुरः तस्माज्जिज्ञासुर्बहुतः सम्प्रतं प्रगदाज्यं मापसोस्तौ श्रेवायभियानारण्याग्राम्याश्च ये तस्माज्जिज्ञासुर्बहुतरिचः सानि जिग्निरे छन्दाकुशिजिग्निरे तस्माद्यजसुमाद्यजायत तस्माद् केचो भयादतः गावो हरिग्निरे तस्माज्जाता अजावयः तं तं वरैर्वोचं पुरुषं जातमग्रतः हेन देवादिदन्तसाध्यारिकय सजेजित्पुरुषं ददधो कविधाभ्यकल्पयन् मुखक्किमशासीत् किं बाहु किमोरूपादाौ चेते ब्राह्मणो शमकमासेवाहूराजन्यः कृतः ऊरु तदिशयद्वैश्यः पृथाग्शूद्रो अजायत चन्द्रवामनशोदारचिषोः सूर्यो अजायत सूत्राद्वायुश्रवणास्य मुखाग्निरजायत नाभ्यासीदन्तर्चगोऽसि श्रोदेवः समोदकाभ्यां भूमिदिशः सोप्रान्तथा लोकान् अकल्पयन् जितपुरुषेण हविकादेवाद्नमतन्वतः भवन्तो शासी राज्यं दीर्घमयिमः सरद्भविः शब्दाशासन्नपरितः स्त्रीः शब्दसमिधाः कृताः देवाजिजिदन्तन्नवानाः वर्णन् पुरुषं पुरुषं मादिग्नेन तृणमयदन्तलेवस्तानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः सुचन्द्रपूर्वे साध्याः सन्ति देवाः ध्वः संभृतः पृथिवी अथ संस्वकर्मणः समोर्तकाग्नेतस्य दुष्टाभिधद्रूपमेति तन्नमर्त्य देवतवामादानमग्रे भेदाहमेदं पुरुषं महन्तमादित्यवर्णन्तमसः परस्तादतमेव विदित्वादिकृत्यमेति नान्यः पन्था विद्यते यनाया प्रजापतिशरदिगर्भे अन्तर्जायमानः बहुधा विजायते तस्य योनिं परिपश्यन्ति हीरार्जुमिन्हतु भुवनानि तस्मात् देवेभ्यः आदपतिजो देवानां पुरोहितः पूर्वोदो देवेभ्यो जातो नमो रुचाय ब्राह्मणेरुचं ब्राह्मणं जनयन्तो देवा अग्रे प्रादुर्भुवन्नः जित्वैवं ब्राह्मणो विद्यस्य देवा असन्वसे श्रेष्ठते रश्मिशुभ्या बहुरात्रे वासवे नक्षत्राणि रूपमस्मिनौ व्याप्तं मायुषन्निकाला मम्मैकालौ सर्वलोकं मैकाला हरिः ओं आसूजितानो भगवो न भीमो घना घनः सोभटचरिकडी नाम संक्रन्दनो निमिगैकवीरः सद्गुसेनादिशाग्निन्द्रः संक्रन्दनेन निमिगेण शुण्डनादित्कारेण दशमनेन दशुण्डना तदिन्द्रेण जयतः बन्धुः नरैगोस्तेन विनाशैगोस्तैः शनिभङ्गिर्वशी सगुसृष्टा सैधैन्द्रो गणेन सगुसृष्टा सोमबाबाहु सुधिव्रधन्वा प्रतिहिताभिरक्तः बृहस्पति परिदीयारथेन रक्षोहमित्रा अपवाधमानः प्रभञ्जस्त्रेणाः प्रिमणो जधाजयन्मा जयन्नस्माकमित्यवितारदानां मा बलविन्यस्तविरः प्रवीरः
समर्पाजी शहमानौरः विवीरो अभिसुतवासहोजा जैत्रामिन्द्ररथमाकृष्णगोविद गोत्रविदं पुत्रवाह जयन्तमजा प्राणडन्तमोजसायमगोसजातानुवीरैध्वमिन्द्रगोसखायो अनसर्गूरभ्रह्म अनिगोत्राणि सहसागाहमानो दयो वीरः सुतमन्युरिन्द्रः दिशमनः वृद्धनाकाळजिभ्योत्माकगुरुसैना अवतु प्रसु इन्द्रः सान्येता बृहस्पति दक्षिणादिनः पुरयेतु सोमहादेवसेनानाम् अभिरञ्जतीनां जयन्तीनां मरुतो जन्तु ब्रह्म इन्द्रस्य विष्णो वरुणशालाज्ञा आदित्यानां मरुतागुसुभो ब्रह्मा महामनसम्भुवनस्यापानां गोगो देवानां देवतामुदस्ताद उल्लरिकयामुखण्णादिभानि सुतवानां मामगानां मनादिसूद्भृताहन्वादिनां निदतानां जयतां जन्तु भोगाः अस्माकमिन्द्रः सुप्रदे पृथ्वजे कञ्जारिकवसारयन्तु अस्माकं वीर उत्तरे भवन्तु स्मा उदेवा अवताहवेको अनेकाञ्चितं प्रतिलोभयन्ति ग्रहाणाङ्गण्डविपरेहि अभिप्रेहि निर्दहसु शोकैरन्धेनामिन्द्रास्तमसा तजन्ताम् अवसृष्टा परापदा सर्वे ब्रह्मसुकृते गच्छामिन्द्रान् प्रभ्य स्वामामिकान् कञ्चनो जिगः प्रेता जयता नर इन्द्रो वः सर्वदक्षतो ग्रावः सन्तु वाह भुवनाग्र्या जता तथा सौजा सेनामरुतः परेकामभीतिनो ओजसास्पदमाना काङ्गोहततमसमप्रतेन जतामि अन्योन्यन्न जानन्ना जतवाणाः सम्पदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिजतिः सर्वमजच्छतु स्वाहा सर्वमजच्छतु मनमाडिते वर्मणाच्छादयामि सोमस्वाराजामृतेनानुहस्तां माहुर्भरीयो वरिष्ठे प्रणोति जयन्तन्त्वानुदेवा मदन्तु हरिः ओं मा मध्वादिशक्योतु सौम्यं मध्वायजन्यापदा भाविभूतं मा भातजूतोजो अभिरचतित्मनाः प्रजाः पुपोकपुरधाभिरायति उदिति अञ्जातवेदसन्देवं वहन्ति केतवः दशे स्वाय सूर्यं मा जेनापावगच्छसा उरण्यन्तजना अनुतं वरुणपश्यति देव्या मध्वर्जु आगतगोरथे सूर्यध्वजा मध्वादिनगो सवञ्जादयितं पृथ्वदायं तेन सिद्धं देवानां पृथ्वदा पूर्वता विश्वते मता ज्येष्ठता तिम्बरैकदुर्विदं मा प्रतीचीनं व्रजनन्दो हसे धनिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेन शोधयत् श्रीगर्भा ज्योतिर्जरायुरस्वाभिमाने इमावागुसङ्गमे सूर्यशिशुचूर्णविप्रभीलिहन्ति चिदं देवानां मुदगादनीकञ्चक्षुटुं त्रिशापरुणशाग्नेः आप्राद्यावा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तथा आनैडाभिर्विदते सुसतिं विश्वानरः सविता देव एतु अभिजताजुवानो मसदानो विश्वञ्जगदभितुवे मनीगाददियक्षवित्राहन्नुदगाहि सूर्य सर्वन्तरिन्द्रवसे तरणे विश्वदरे सतयो विस्कृतस्य विश्वमाभः शिरोचनं माद सूर्यस्य देवत्वन्तन्माहितो मध्याकटोर्भिततगुं सञ्जभार जडेदैक्तहरितः सतस्तदात्री वासतनुते शिवसैतन्मित्रश्च विचक्षे सूर्यो रूपं कीर्ते देवरूपस्ते अनन्तमन्यदूतस्य पादः कृष्णबन्धरितः संभरन्ति वृणमहासि सूर्यवलद्यमहासि महते सतो महिमापानस्यदेध्यादेव महासि वट्सूर्य सर्वसा महासि सुरदेव महासि मन्नादेवानां सूर्यः पुरोहितो ज्योतिगदाभ्याम् श्रावन्तैव सूर्यं विश्वेदिन्द्रस्य पृच्छतात्वसो निजाते जगमानवोषः प्रतिभागान्नदीधिमाद्यतीवा उदिता सूर्यशनिरगुं हसाभिव्रता निरवद्यात्ता तन्नो मित्रो भरुरो मामहन्तमदितिः सिन्धुः पृथिवी उददेवो आकृष्णेन दत्सा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सवितारथेना देवो जाति भुवनानि पश्यन् हरिः ओं मा भूर्भुवः स्वः नमस्ते रुद्रमन्यवौतोदैकवे नमः बाहुव्यामुदते नमः जाते रुद्रशिवातनोरघोरापापकाशिनी तयास्तमासन्तमया गिरिसन्ताभिचाकसीः जामि गुङ्गिरिसन्तहन्तु विवर्गतवे शिवाङ्गिरे तताङ्कुरमाहिगुंसीः पुरुषं जगतः शिवेन पश्चात्वा गिरिसाक्षावदामसि जतानः सर्वमिच्छागतश्मगुं सुमना सदा यमोचति दुर्गावृतमोदेभ्यो एकगायुः शस्त्रवाञ्जं वयं श्रवास्य जातु धान्योधराचिः परासुवासौ जिताम्रो अरुडौदगुरु सुमङ्गलः देशेन गुरुद्राभितो निश्चिताः सहस्रसो वैकागुहेडैमहे असौजो श्रीपतिनीलग्रीवो विलोहितः हुतैनं गोपादृशन्नदृशन्नुदहार्चः सदृष्टो मृणयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुजो अतोजेयसिमानो हन्तेभ्यो करन्नमः ब्रह्मञ्च धन्वानसौ भूयोर्राज्ञोर्जामा धर्षते हतैभवः पराता भगो पाभिजन्द्रहो कवलिनो रिसल्यो मानवादानि सन्नस्य लाइभवा भूषणे गङ्गतिः जाते हेतिर्वेढुषमहते बहुवते धनोदया स्वामिसुदेशमया परिभुजा परिते धनोदयो हेतिर्स्वामिविडक्तु विश्वतः अधोजाय कुजसमारे स्मन्निधे धम्मावदित्य धनटगु सहस्राक्षसते गुहे निसिज्जकल्याणामुगादिभोनः शुमना भवानवसायुधाय नाथदाय गप्रभे भाभ्यामुदिते नमो भाभ्यान्तव धन्वने महन्तमदमानव परकम्मानव क्षन्तमदमानव चिदं मानव वधीः विद्रं मोदमाचरं मानः
प्रियास्तन्वोरुद्राजीरिकामानसो वेदनयमानायुगमानो भोगमानो श्रेगुरीरिकामानो वीरानुरभामिनो वजीदे हरिमन्तः सतमिदा हवामहे नमो हिरण्यवाहवे सेनान्ये सांजपतये नमो नमो ऋषेभ्यो हरिकेशेभ्यां सूरांपतये नमो नमः सुखिंजराय द्विमदेपदीनां पतये नमो नमो हरिकेशाय विविधिने पुष्टानां पतये नमो नमो उलुसाय व्याधिने नानां पतये नमो नमः भवस्य तेजकां पतये नमो नमः रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूर्याय हन्देवनानां पतये नमो नमः रोहिताय सपदे विचाराणां पतये नमो नमः भुवन्देवादिश्रुताय उपदीनां पतये नमो नमः मन्त्रिणाय वाणिज्याय विचाराणां पतये नमो नमः उच्चैर्घोगाय गृह्यते पदीनां पदये नमो नमः कृष्णाय दयाधावते स्वानां पदये नमो नमः सामानाय व्याधिनीनां पदये नमो नमः निखङ्गिडे कुकुलास्तेनां पदये नमो नमः निचेरवे परिचराय रण्यानां पदये नमो नमः वञ्चते परिवञ्चते स्थायुनां पदये नमो नमः निखङ्गडाय धीमते तस्कराणां पदये नमो नमः श्रीगायभ्यो निगाय सुभ्यो मुषलतां पदये नमो नमः श्रीमद्भ्यो नक्तं चतुर्भ्यो विक्रन्तानां पदये नमो नमः नमः श्रीगिरिगिरिचराय कुलञ्चानां पदये नमो नमः एकोमद्भ्यो धन्वानिभ्यो चमो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यो चमो नमो नमः आयुक्षभ्यो सद्भ्यो नमो नमः विष्णुभ्यो दिभ्यो नमो नमः स्वभ्यो जागृभ्यो नमो नमः स्यानेभ्यः सीनेभ्यो नमो नमः नमस्तिष्ठभ्यो धावद्भ्यो नमो नमः सभाभ्यः सभापतिभ्यो नमो नमः स्वभ्यो सपतिभ्यो नमो नमः आभ्यादिभ्यो विजन्तिभ्यो नमो नमः उडाभित्रगोहतेभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः भ्रातेभ्यो भ्रातृभ्यो नमो नमः गृहेभ्यो सपतिभ्यो नमो नमः विरूपेभ्यो स्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमः रथभ्यो रथेभ्यो नमो नमः चतुर्भ्यः संग्रहीतभ्यो नमो नमः महद्भ्योर्भगेभ्यो नमो नमः नमस्तचारेभ्यो नमो नमः कुलालेभ्यः कर्मारेभ्यो नमो नमः निषादेभ्यः पुञ्जिष्टेभ्यो नमो नमः सुनवेभ्यो नमो नमः श्रीभ्यो सपतिभ्यो नमो नमः वाय च रुद्राय च नमः सर्वाय च भगवते च नमः उग्राय च भीमाय च नमः गिरेवधाय स्थितिगण्डाय च नमः कवर्दिने च तगेशाय च नमः सहस्राक्षाय सद्धन्वने गिरिशयाय सुदृष्टाय च वेणुष्टमाय च गोदे च नमो हंसवाय च वामनाय च नमो बृहदे च वरिकीयसे च नमो वृद्ध्याय च सावृद्धे च नमो ज्ञाय च भृमाय च नमः आसवे च धीराय च नमः सीज्ञाय च सेभ्याय च नमः ऊर्म्याय च उषन्याय च नमो नादीयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पुर्जाय च नमो ज्याय च भगवाय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च उषन्याय च नमो ऊर्ध्याय च कल्याय च नमः वन्याय च क्षयाय च नमः श्रवाय च हिंसवाय च नमः सुवेलाय च सूरताय च सूराय च भेदिने च नमो विल्मिने च कौचिने च नमो वर्मिणे च वरुदिने च नमः सुताय सुसेनाय च नमो दन्तधियाय च हनन्याय च नमो कृष्णवे च प्रमसाय च निगङ्गिडे चेकुदिमते नमस्तिक्षिणे वेजुने स्वायुधाय सुधन्वने च नमः सुद्याय च द्याय च नमः काट्याय च निप्याय च नमः कूल्याय सरस्याय च नमो नादेयाय च वैश्यन्ताय च नमः कूप्याय च उड्याय च नमः विद्याय च तप्याय च मेघ्याय च विद्याय च नमः भर्क्याय च वर्क्याय च नमः वात्याय च रेक्म्याय च वास्तव्याय च वास्तुपाय च नमः सोमाय च गुणाय च नमः ताम्राय च गुणाय च नमः संगवे च पुष्पदये च नमः उग्राय च भीमाय च नमो ग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हन्नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभाय च मयभ्वाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च नमः वाज्याय च वाज्याय च नमः रुद्राय च उत्तराय च मस्तिज्याय च कुल्याय च नमः संजयसख्याय च भेण्याय च नमः सिकत्याय च भ्रवाज्याय च नमः किघोशिलाय च चिराय च नमः कवलिने च कुलस्थले च नमः रिण्याय प्रपद्याय च नमो भृज्याय च नमः भृज्याय च गोष्ठ्याय च नमः तिल्प्याय च हृदयज्याय च नमः वीख्याय च नमः काट्याय च घोरिष्ठाय च नमः सुग्याय च हरित्याय च नमः प्राकुसुग्याय च रजस्याय च उल्प्याय च नमः उद्भ्याय च दोर्भ्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुणनाय च विघ्नते च नमः आकिदते प्रकिदते च नमः इकुकृद्भ्यो धनुषो कृद्भ्यो वृषभो नमो नमो महद्विकेभ्यो देवानाकृद्भ्यो नमो विक्षिणत्केभ्यो नमः आनिहतेभ्यः द्रावे अन्धसरस्वते दरिद्रनीललोहिता आसां प्रजानां मेघां वसूनां माभे मारो गोचरः किंचनाममदा इमा रुद्रा तव सेकपटीने छयधीराय प्रवरामहे मतीः तथा संसद्विपदे चतुपदे विश्वंकृष्टंग्रामे श्रीन्ननातुरं मा जाते रुद्र शिवातनोः शिवार स्वाहा भेगजी शिवार्तस्या भेगजी तयानो मृडजीवसे परिणो रुद्रस्या परिद्वेगं द्रुमतिरघायो भवति रामघोत तनुस्वामी वातायतनयाय मृडामि ढोषामसि भोनः सुमना भव तन्मे वृक्ष आयुधं निधाय कृतिं वासना आचर पिनाकं विभ्रदागहि विकृलोहिते नमस्ते अस्तु भगवः जास्ते सहस्रगो हेतयोस्मन्निबन्धतः सहस्राणि सहसो बाहुस्तौ हेतया तासामीशानौ भगवः पराचीनां मुखाकटि असङ्ख्याता सहस्राणि चेदता दिवोऽन्याम्ना देवाकुसहस्रयोजने वधन्वानि तन्मसि
अस्मिन् महद्रडन्तरिक्षे आधीते गागुसहस्रयोजनेव धन्वानि धन्वसि नीलग्रीवाः सिद्धिघण्टाधिपगोरुद्रावपसिताः ते गागुसहस्रयोजनेव धन्वानि धन्वसि नीलग्रीवाः सिद्धिघण्टाः सर्वाधक्षमाचराः ते गागुसहस्रयोजनेव धन्वानि धन्वसि ये वृक्षे पितृपिञ्जराय नीलग्रीवो विरोहितः ते गागुसहस्रयोजनेव धन्वानि धन्वसि ये भूतानां अधिपतयो विशिकासः कपटिनः ते गागुसहस्रयोजनेव धन्वानि धन्वसि जे पटां प्रतिशैल ऐलदायुधा ते गागुसहस्रयोजनेव धन्वानि धन्वसि जे तीर्थानि विदरन्ति श्रीकाहतानि गङ्गिणः ते गागुसहस्रयोजनेव धन्वानि धन्वसि जे नेक्दियन्ति वात्रे कुपयतु जनानां ते गागुसहस्रयोजनेव धन्वानि धन्वसि जाहि तावन्त भूयागु शस्यादिशोद्रावितस्थिरे ते गागुसहस्रयोजनेव धन्वानि धन्वसि नमोऽस्तु रुद्रेभ्यो जे दिजे जे विजे कामवर्कमिगवः तेभ्यो दशप्राचिद्दशदक्षिणा दशप्रतीचिद्दतो दीचिद्दशोद्वाः तेभ्यो नमोऽस्तु तेन वन्दतेन प्रणयन्तु ते चन्द्रिमो शिशनो दृष्टितमेकाञ्चं भेदतमः नमोऽस्तु रुद्रेभ्यो जे अन्तरिक्ष जे कामवातैकवः तेभ्यो दशप्राचिद्दशदक्षिणा दशप्रतीचिद्दशो दीचिद्दशोद्वाः तेभ्यो नमोऽस्तु तेन वन्दतेन प्रणयन्तु ते जन्दिगमो शिशनो दृष्टितमेकाञ्चं भेदतमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे कामण्डमिगवः तेभ्यो दशप्राचिद्दशदक्षिणा दशप्रतीचिद्दशो दीचिद्दशोद्वाः तेभ्यो नमोऽस्तु तेन बन्धुतेन प्रणयन्तु ते चन्द्रिमो शिशनो दीक्षितमेकाञ्चं भेदतमः हरिः ॐ मा स्वः भुव भू ॐ मा वय भू सोमभृतेतम मनस्तनुगुणव्रतः प्रजावन्तः सचेमहि एकते तदभागा सहस्राम्बिकया तञ्जुस्वः एकते तदभागा कृष्णे वसुः अवरुद्रमह्यपदे मन्त्रम्बकं वा जथानो वसिष्ठसुजिजथानां श्रेयसुस्मृत्यथानो व्यवसायात् वेगजं सिद्धेकजङ्गवीश्वाय पुरुषाय भेगजं मा सुखं मेघाय मेक्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा प्रभारुकमेव वन्धनामृतो क्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवीजनं मा प्रभारुकमेव वन्धनाद्यो क्षीयमामुतः एतते रुद्रावसन्तेन पुरो जगतोदीः अवततधन्मा विनाकावतः कृतिवादा हि गोसन्नः शिवोतीः त्रायुगं जमदग्नेः कश्यपशत्रायुगं मा दिदेवे कुत्रायुगं तन्नो सुत्रायुगं मा ॐ शिवो नामाश्चदिते पता नमस्ते सुमामाहिजोतिः निवर्तयाम्यायुतेनाध्याय वृजनाय राय स्फोगाय सुप्रजात्वाय सभिज्याय हरिः ॐ मा वृषभीमशदान्तस्य धनिश्च साधुवाच भीवाच विक्षिपः स्वाहा अग्निगोहृदयेनासनिगं हृदयाग्नेणपदपदे तदेन भवन्त्यता सर्वं मातृष्णाभ्यामीशानं मन्युनां महादेवमन्तः परशुवीनोग्रं देवं परशुनापाशिशानुः सिञ्जेन कोश्याभ्याम् उग्रल्लोहितेन मित्रगूसौ भृत्येन रुद्रादौ भृत्येन्द्रं पक्रीडेन मरुतबलेन साध्यान् प्रमुदा भवस्य कण्ठ्यभूमृतिशान्तः परिशवे महादेवस्य जागृशरस्य परिष्णु पशुपतेः पुरीकातो हरिः ॐ नमः शम्भवाय तमयभवाय च नमः शङ्कराय तमस्कराय च नमः शिवाय च शिवधराय च हरिः ॐ मा बाधशमे प्रथमशमे प्रयतिशमे प्रसिद्धिशमे धीतिशमे कृतुशमे सशमे श्लोकशमे श्रवशमे श्रवशमे सुतिशमे ज्योतिशमे सशमे जिनेन कल्पन्तां मा प्राणशमे पानशमे व्यानशमे सुशमे चितञ्चमे आधीतञ्चमे वाच्यमे मनशमे चक्षुषमे स्वप्नशमे जगतशमे बलञ्चमे जिनेन कल्पन्तां मा ओजशमे सहचमात्माशमे तनुशमे सर्वशमे वर्मशमे गानिशमे सेनिशमे परपुरुषमे सूर्याणिशमायुषमे जराशमे जिनेन कल्पन्तां मा ज्योतिषञ्चमे आदित्यञ्चमे मन्युषमे भामशमे वशमे भृशमे जयमाचमे महिमाचमे मरिमाचमे प्रातमाचमे वरिकमाचमे द्राघिमाचमे वृद्धञ्चमे वृद्धिशमे जिनेन कल्पन्तां सत्यञ्चमे सिद्धाचमे जगच्चमे धनञ्चमे विद्वञ्चमे महचमे कीडाचमे मोदशमे जातञ्चमे जानिकमाणञ्चमे सुक्तञ्चमे सुकृतञ्चमे जिनेन कल्पन्तां यतञ्चमे वृद्धञ्चमे समञ्चमे नामञ्चमे जीवादिचमे दीर्घायुष्मञ्चमे नामतञ्चमे भयञ्चमे सुखञ्चमे शौकाचमे सिद्धञ्चमे जिनेन कल्पन्तां जन्ताचमे धताचमे क्षेमचमे वृत्तिचमे विश्वञ्चमे विश्वञ्चमे महचमे संविचमे ज्ञातञ्चमे सूक्ष्मे प्रसूक्ष्मे श्रीरञ्चमे लयश्चमे जिनेन कल्पन्तां संचमे चम्यञ्चमे नुकामचमे कामचमे सोमनचमे भगचमे द्रमणञ्चमे भद्रञ्चमे श्रेयश्चमे वसीयश्चमे शशमे जिनेन कल्पन्तां उच्चमे सुगताचमे पयचमे रसुचमे
गिर्दंजय मधुजमय संदेशमय सुपीतिशमय कृतिशमय वृष्टिशमय जयत्रंजमय भुजंजमय जिनेनगल बंदाम्मा रेशमय रायशमय दुष्टंजय कुचिजमय विभुजमय प्रभुजमय पूर्णंजमय पूर्णतरंजमय कुयवंजमय छदंजमय नंजमय शिक्षमय जिनेनगल बंदाम्मा विदंजमय वेद्यंजमय भूतंजमय भविजंजमय सुगंजमय सुपद्यंजमय रिधजमय रिधजमय कृतिशमय मतिशमय सुमतिशमय जिनेनगल बंदाम्मा वीहेशमय जावाशमय माताशमय दिलाशमय मुदगाशमय कुल्लवाशमय प्रियंकवशमय वशमय श्यामाकाशमय नीवारशमय गौधमाशमय मसूरा नगर मंदाम्बा अस्माचमे प्रतिकाचमे गिरेशमे प्रभुदाचमे सिकदाचमे वनस्पतेचमे हिरण्यंचमे श्यामंचमे लोहंचमे शेषंचमे त्रिभुजमे जने नगर मंदाम्बा अग्निशमा आपशमे वीरधृशमा लोकवेशमे कृष्णपिचाचमे कृष्णपिचाचमे ग्राम्याचमे पशुवान्याचमे वितंचमे वितिशमे भूतंचमे भूतिशमे जने नगर मंदाम्बा वसुचमे वसतिशमे कर्मचमे सतिशमे धर्मचमा एमाचमा इत्याचमे गतिशमे जने नगर मंदाम्बा अग्निशमा इंद्रशमे सोमशमा इंद्रशमे सविताचमा इंद्रशमे सरस्वतीशमा इंद्रशमे भूकाजमा इंद्रशमे बृहस्पतिशमा इंद्रशमे जने नगर मंदाम्बा इंद्रशमा इंद्रशमे वरुणशमा इंद्रशमे धाताचमा इंद्रशमे कृष्णाचमा इंद्रशमे मरुदशमा इंद्रशमे विशेषमे देवा इंद्रशमे जने नगर मंदाम्बा पृथ्वीचमा इंद्रशमे अंतरिक्षमा इंद्रशमे देवशमा इंद्रशमे समाजशमा इंद्रशमे नक्षत्राणिशमा इंद्रशमे देशशमा इंद्रशमे जने नगर मंदाम्बा गुणशमे रश्मिदा देशमे दीपतिशमा उमागुसुचमे अंतर्जामशमे चमा इंद्राग्नमे इंद्रवायुशमे मैत्रावरुणशमा अश्विनशमे कृतिस्तानशमे सुप्रशमे मंत्रीचमे जने नगर मंदाम्बा आग्रहणशमे वैश्वदेवशमे ध्रुवशमे वैश्वानशमा इंद्राग्नशमे महावैश्वदेवशमे मूर्ति अर्चमे निष्केवल्यशमे सल्कृशमे सरस्वतशमे पाग्निवतशमे आर्योजनशमे जने नगर मंदाम्बा ध्वजशमे समसाचमे वायुव्यानिशमे द्रोणकलशमे गावडशमे धृतवडेशमे ऊटवचमे आधुनीयशमे वेदिशमे वर्हिशमे वृतशमे सदागारशमे जने नगर मंदाम्बा अग्निशमे घर्मशमे गर्गशमे सूर्यशमे प्राणशमे स्वशमे ध्रुशमे पृथ्वीशमे दितिशमे देवशमे गुणयः सतवर्योनिशमे जने नगर मंदाम्बा वृद्धंचमे रतंचमे तपस्यमे संवत्सरश्चमे होरात्रे ऊर्वष्टि ग्रहणत्तरे चमे जने नगर मंदाम्बा एकादशमे त्रिशमे पंचदशमे सप्तदशमे नवदशमे एकादशमे त्रयोदशमे पंचदशमे सप्तदशमे नवदशमे एकविंशतिशमे त्रयोविंशतिशमे पंचविंशतिशमे सप्तविंशतिशमे नवविंशतिशमे एकत्रिंशतिशमे त्रयोत्रिंशतिशमे जने नगर मंदाम्बा चतुर्दशमे षष्ठमे द्वादशमे गोडशमे विंशतिशमे चतुर्विंशतिशमे अष्टाविंशतिशमे द्वात्रिंशतिशमे षट्त्रिंशतिशमे चतुर्वारिंशतिशमे चतुश्चत्वारिंशतिशमे अष्टाचत्वारिंशतिशमे जने नगर मंदाम्बा त्रिविंशतिशमे तृतीयवाक्यमे त्रिजौहितमे पंचावीचमे त्रिवसिचमे त्रिजसाचमे त्रिजवाक्यमे त्रिजौहिचमे जने नगर मंदाम्बा पृष्ठवाक्यमे पृष्ठौहिचमा उच्चाटमे रेखावश्यमे वेहश्यमे नवश्यमे धेनश्यमे जने नगर मंदाम्बा बाधाय स्वाहा पिजाय स्वाहा कृतवे स्वाहा वसवे स्वाहा सत्पदे स्वाहा धेनो मुग्धा स्वाहा मुग्धा विद्युषिनाय स्वाहा विद्युषिनाय अंतिनाय स्वाहा अंत्याय स्वाहा भवनाय स्वाहा भुवनस्पतये स्वाहा धीपतये स्वाहा प्रजापतये स्वाहा यन्तेराणि पुत्रादान उज्जेत्वा विष्टा प्रजानात्वा विपत्याय आयुज्जनेन कल्पतां प्राणोज्जनेन कल्पतां चक्षुर्जनेन कल्पतां भूक्षेत्रज्जनेन कल्पतां वाक्जनेन कल्पतां मनोज्जनेन कल्पतां आत्माज्जनेन कल्पतां ब्रह्मज्जनेन कल्पतां ज्योतिर्जनेन कल्पतां स्वज्जनेन कल्पतां कृष्णजनेन कल्पतां यज्ञोज्जनेन कल्पतां स्त्रोमसिद्धजिश्वारिदासामृतं च रथञ्च स्वादेवा अनामामृता अभूम प्रजापति प्रजा अभूमविष्टि स्वाहा हरिः ओम मारिचम्बा चन्द्रपति मनोजितो प्रपति राम प्राणं प्रज्ञे चतुर्चैत्रं प्रज्ञे वालूडः सहोजो वै प्राणापाणौ जन्मे छिद्रं चक्षुषो हृदस्यामनुसो वरित्रनामा बृहस्पतिर्मे दधातु सन्नो भवतु भुवनस्य स्मृतिः ॐ भूर्भुवः स्वः ओम कयान सुद्रा भवदूति सदा प्रधा सका कया सचिष्टया मृता कया स्तोस्त्यो मदामभू विशिष्टो मत्सन्धसः जेवसु अभिकुणासखीनां वरिता जवीतकाम्मा सुतं भवस्य स्यूतभीतयास्तु उद्याग्रमन्दासि भरतयास्तु उद्या आभरा इन्द्रो
विशस्य राजति शन्नो अस्ति द्विपदे सञ्चित्पदे शन्नो मित्रः शन्नो वरुणः शन्नो भव्यामः शन्न इन्द्रो बृहस्पति शन्नो विष्णुरुक्रमः शन्नो वातः पोताग्यो शन्नस्तपतिसूर्यः शन्नः पुरन्देवः पर्जन्यो अधिवर्ततु अहानिशं भवन्तु नः सखो रात्रिवृत्तिदेवताम्मा शन्न इन्द्राग्निः भवतां ममो मभिः शन्न इन्द्रः वरुणो रातः शन्न इन्द्रः पूष्णौ भाजसुतौ समिन्द्रः सोमाय समिताय संजोः सन्नो देवी रविष्णाभो भवन्तु पीतः संजो रविश्रवन्तो नः सोना पृथिविनो भवानक्षराणि वेसनि दशानः सर्वसप्ताह आपोष्टामयो भोस्तानौ ऊर्जे दधातनामहे ललाय ससति योगः शिवतमोरसस्य भाजयते हनांसति देवो मातरः तस्मा अरंगमा ममोस्या छयाजिनमता आपूजनयता जनः देवो शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिविषये देवाः शान्तिः ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ईदृशे दृको हमामित्रस्य चक्षुषा सर्वाणि भूतानि समीक्षन्तां मामित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षेमित्रस्य चक्षुषा समीक्षामहे दृते दृको जोक्ते सन्द्रसि जिव्या सम्मानमस्ते सम्मानमस्ते हरसि सोचिके अन्यास्ते संयुगतः पावकोशमभ्यासिको भव नमस्ते अस्तु विदिते नमस्ते तन्नं इतवे नमः नमस्ते भगवन् त्वा समीहसि यतो यतः समीहसि ततो नो अभयं गुरु शन्नः गुरु प्रजाभ्यो पशुभ्यः सुनित्यान आपो भया सन्तुजो दुग्मः चक्षुदेवहुतं पुरस्तात् शुक्रमुचरतप्स्येम सरधः सतं जीवेन सरधा सतभूषण्याम सरधा सुतम् सरधा सुतमदीनां श्याम सरधा सुतं भूयस्य सरधा सतात् हरिः ओं स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः लोका विश्ववेदाः स्वस्ति नः ऋचो अरिष्टनेमिः स्वस्ति नो बृहस्पति दधातु अम्बरः पृथिव्यं वयोपदीहो भयेदिव्यन्तरिक्षे वयोधाः प्रसुतिः प्रदिशादन्तु भर्यम्मा विष्णोरणादविष्णोः विष्णोः सर्वस्य विष्णो ध्रुवसि वर्षं विष्णुत्वाग्निदेवता धातो देवता सूर्यो देवता चन्द्रमा देवता वृषभो देवता मित्रा देवता त्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता भगवो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवश्यमा भवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कुलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रधुमनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा अस्तु सदाशिवो नमः ॐ शिवो नामास्मृतिते पिता नमस्ते अस्तु मामायतु श्रीः निवतयाम्यायुतेनाद्याय प्रजननाय राय स्वोगाय सुप्रजास्वाय सुविद्याय ॐ विश्वानि देव सवितुर्भुलिमानि परासुर भगवान् तन्नः शिवो निर्वहो शान्तिरन्तरिक्षणो शान्तिः पृथिवी शान्तिरावः शान्तिरोहरः शान्तिः वनस्पतयः शान्तिर्षभे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे कामायितमिदानं गुरुसो यत्सां सर्वे काम्ये वैनवेदानं गुरुसेन विविञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं उज्जयन्यां महाकाला ओंकाराममलेश्वरं परल्यां वैद्यनाथं च रागिन्यां भीमशङ्करं चेतुवन्दे तु रामेशां नागेशं दारुणाधुने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीजते हिमालये तु केदारं घृतमेधं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठे नरः सप्तजन्मकृतं पापविस्मरणेन विनश्यति यदक्षरप्रभ्रष्टं मात्राहीनं चेत् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर
त्र्यम्बकं जगामहे सुगन्धिं पुष्टिवर्धनं माधवारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जगामहे सुगन्धिं प्रतिवेदनं प्रवारुकमिव वन्दना नित्योर्मुक्षीयमामृतः